प्रकीर्णपद्धतिः एकोनत्रिंशी विधौ प्रवृत्ते यद्द्रव्यं गुणसंस्कारनामभिः श्रेयस्साधनमाम्नातं तत्पदत्रं तथास्तु मे। विधौ प्रवृत्ते यद्द्रव्यं गुणसंस्कारनामभिः श्रेयस्साधनमाम्नातं तत्पदत्रं तथास्तु मे। मधुरस्मितरम्यमौक्तिकश्रीः विशसि व्यञ्जितमञ्जुळप्रणादा सहरङ्गनृपेण वासगेहं तनुमध्यामणिपादुके त्वमेका। शुभशब्दविशेषसंश्रुताभिः भवती शौरिपदावनिक्रियाभिः अनुतिष्ठति नूनमाश्रितानाम् अखिलोपद्रवशान्तिकं नवीनम्। मणिभिर्मधुवैरिपादरक्षे भवती विक्रमणे प्रवर्धमाना युगपद्भवतां युगान्तकाले दिवि लक्ष्मीं विदधे दिवाकराणां। मञ्जुस्वनां मणिमयूखकलापिनीं त्वां दृष्ट्वा कपर्दसविधे विनिवेश्यमानां गूढीभवन्ति गरुडध्वजपादरक्षे फूत्कारवन्ति पुरवैरिविभूषणानि। मध्ये परिस्फुरितनिर्मलचन्द्रतारा प्रान्तेषु रत्ननिकरेण विचित्रवर्णा पुष्णासि रङ्गनृपतेर्मणिपादुके त्वं चक्षुर्वशीकरणयन्त्रविशेषशङ्कां। पादेन रङ्गनृपतेः परिभुज्यमाना मुक्ताफलप्रकटितश्रमवारिबिन्दुः उत्कण्टकामणिमयूखशतैरुदग्रैः सीत्कारिणीव चरणावनि सिञ्जितैस्त्वं। दूरप्रसारितकरा निनदैर्मणीनाम् आयाति दैत्यरिपुरित्यसकृद्ब्रुवाणा दैत्येश्वरानभिमुखान् जनितानुकम्पा मन्ये निवारयसि माधवपादुके त्वम्। अच्छेद्य रश्मिनियतक्रमरत्नधुर्या निष्कम्पकूबरनिभं ददती प्रतीकं क्रीडागतेषु मधुचित्पदपद्मलक्ष्म्याः कर्णीरतस्त्वमसि काञ्चनपादरक्षे। मञ्जुस्वनामरतकोपलमेचकाङ्गी शोणाश्मतुण्डरुचिरामणिपादुके त्वं। पद्माविहाररसिकस्य परस्य यूनः पर्यायतां भजसि पञ्जरशारिकाणां शोणोपलैश्चरणरक्षिणि संश्रितेषु छायात्मनामरतकेषु तवावगाढः अन्वेति शौरिरभितः फलपङ्क्तिशोभिनी आत्मानमेव शयितं वटपत्रमध्ये स्फीतं पदावनि तव स्नपनार्द्रमूर्तेः आसागरं ततमभूत्मणिरश्मिजालं लीलोचितं रघुसुतस्य शरव्यमासन् यातूनि यस्य वलयेन निवेष्टितानि रत्नांशुभिस्तव तदा मणिपादरक्षे संरज्यमानवपुषां रजनीमुखेषु आकस्मिकागतमदर्शि महौषधित्वं साकेतपत्तनसमीपरुहां द्रुमाणां रामे वनं दशरथे च दिवं प्रयाते निर्धूत विश्वतिमिरा सहसा बभूव भूयिष्ठरत्नकिरणा भवती रघूणां भूयः प्रतापतपनोदयपूर्वसन्ध्या प्रीतेन देवि विभुना प्रतिपादनीयां पादावनि प्रतिपदोदितमञ्जुनादां विद्यां विदुर्भगवतः प्रतिपादनार्हां पारायणागमपयोनिधिपारगास्त्वां मुक्तांशुकेसरवती स्थिरवज्रदंष्ट्रा प्रह्लादसम्पदनुरूपहिरण्यभेदा मूर्तिश्रियो भवसि माधवपादरक्षे नाथस्य नूनमुचिता नरसिंहमूर्तेः सम्भावयन्ति कवयश्चतुरप्रचारां मञ्जुस्वनां महितमौक्तिकपत्रलाङ्गीं स्वाधीनसर्वभुवनां मणिपादुके त्वा रङ्गाधिराजपदपङ्कजराजहंसीं मुक्तामयूखरुचिरां मणिपादरक्षे मञ्जुस्वनां मणिभिराहितवर्णवर्गां मन्ये मुकुन्दपदपद्ममधुव्रतीनाम् अन्यामकृत्रिमगिरामधिदेवतां त्वाम् आसाद्य केकयसुता वरदानमूलं कालं प्रदोषमनिरीक्ष्य रमासहायं
मञ्जुप्रणादरहिता मणिपादरक्षे मौनव्रतं किमपि नूनमवर्तयस्त्वम् वैडूर्यरम्यसलिला महिता मरुद्भिः छायावती मरतकोपलरश्मिजालैः अश्रान्तमोहपदवी पथिकस्य जन्तोः विश्रान्तिभूमिरिव शौरिपदावनित्वम् आद्यो रघुक्षितिभुजामभिषेकदीप्तैः आप्यायितस्तव पदावनिरश्मिजालैः मन्दीचकारतपनो व्यपनीतभीतिः मन्दोदरी वदनचन्द्रमसो मयूखान् मान्या समस्तजगतां मणिभङ्गनीला पादे निसर्गघटिता मणिपादुके त्वम् अन्तःपुरेषु ललितानि गतागतानि छायेव रङ्गनृपतेरनुवर्तसे त्वं रङ्गाधिराजपदपङ्कजमाश्रयन्ती हैमी स्वयं परिगता हरिनीलरत्नैः सम्भाव्यसे सुकृतिभिर्मणिपादुके त्वं सामान्यमूर्तिरिव सिन्धुसुताधरण्योः अभ्यर्चिता सुमनसां निवहैरजस्रं मुक्तारुणोपलनखाङ्गुलिपल्लवश्रीः श्रेयस्करीं मुरबिदश्चरणाद्वयीव कान्तिं समाश्रयसि काञ्चनपादुके त्वं निर्मृष्टगात्ररुचिरा मणिपादुके त्वं स्नातानुलेपसुरभिर्नवमाल्यचित्रा प्राप्ते विहारसमये भजसे मुरारेः पादारविन्दपरिभोगमनन्यलभ्यं नादे पदावनि तथा तव सन्निवेशे निर्वेशनक्रममसाह्यमपाचिकीर्षुः यैरेव लोचनशतैरभिवीक्षते त्वां तैरेव पन्नगपतिश्रुतिमान् बभूव पादावनिस्फुटमयूकसहस्रदृश्या विष्णोः पदेन भवती विहितप्रचारा त्वद्भक्तियन्त्रितजनप्रथमस्य शम्भोः वैकर्तनीमनुकरोति विहारमूर्तिं राज्ये वनेऽपि रघुवीरपदोचितायाः संस्मृत्य गौतमवधूपरिरक्षणं ते मन्ये समाहितधियो मणिपादुके त्वां मूर्ध्ना भजन्त्यनुदिनं मुनिधर्मदाराः त्वामाश्रितो मणिमयूकसहस्रदृश्यां त्वच्चिञ्जितेन सह रङ्गपतिः समुद्यन् आशङ्क्यते सुमतिभिर्मणिपादरक्षे विद्यासकः सवितृमण्डलमध्यवर्ती रत्नाश्रितैर्हरिपदं मणिपादुके त्वं स्पृष्ट्वा करैः श्रुतिरसायनमञ्जुनादा तत्त्वं तदेतदिति बोधयसीव सम्यक् वेदान् प्रतारितवतो विविधान् कुदृष्टीन् आनन्दसुप्रणयिनामनघप्रसादा रङ्गाधिराजपदरक्षिणिरत्नभासा न्यस्ते मुहुर्निजभरे स्थिरतां भजन्त्याः वर्णांशुकं वितरसीव वसुन्धरायाः त्वं चित्रभानुरसि रत्नविशेषयोगात् भुम्ना निजेन परिपुष्यसि पावकत्वं स्वेनैव शौरिचरणावनिचन्द्ररूपा तेजस्त्रयीव मिलितासि तमोपहानः प्रौढप्रवाळरुचिरा भुवनैकवन्द्या रङ्गाधिराजचरणावनिरम्यचन्द्रा संभिन्नमौक्तिकरुचिः सततं प्रजानां तापत्ययं दिशसि तारकितेव सन्ध्या रङ्गेश्वरस्य पुरतो मणिपादुके त्वं रत्नांशुभिर्विकिरसि स्फुटभक्तिबन्धा पादौ विहारयितुमद्भुतसौकुमार्यौ प्रायः सरोजकुमुदोत्पलपत्रपङ्क्तिम् आसन्नवृत्तिरवरोधगृहेषु शौरेः आपादयस्यनुपदं वरवर्णिनीनाम् आलग्ररत्नकिरणा मणिपादुके त्वं मञ्जुस्वनामदनबाणनिगर्षशङ्कां पर्याप्तमौक्तिकनखा स्फुटपद्मरागा रेखाविशेषरुचिरा ललितप्रचारा रङ्गाधिराजपदयोर्मणिपादुके त्वं सायुज्यमाश्रितवतीव समस्तवन्द्या प्राप्ताभिषेका मणिपादुके त्वं प्रदीप्तरत्नारघुराजधान्याः प्रदक्षिणप्रक्रमणादकार्षीः प्राकारमाग्नेयमिव प्रभाभिः
रत्नासने राघवपादरक्षे प्रदीप्यमानास्तव पद्मरागाः प्रायो नरेन्द्रान् भरतस्य जेतुः प्रतापवन्नेरभवन् प्ररोहाः शुभप्रणादा भवती श्रुतीनां कण्ठेषु वैकुण्ठपतिं वराणां बध्नासि नूनं मणिपादरक्षे मङ्गल्यसूत्रं मणिरश्मिजालैः विचित्रवर्णा श्रुतिरम्यशब्दा निषेव्यसे नाकसदां शिरोभिः मधुद्विषस्त्वं मणिपादरक्षे श्रेयस्करी शासनपत्रिकेव स्थिरास्वभावान् मणिपादुके त्वं सर्वं सहा स्वादुफलप्रसूतिः पृथ्वीव पद्भ्यां परमस्य पुंसः संसृज्यसे देवि विभज्यसे च पश्यन्ति रङ्गेश्वरपादरक्षे पूजासुते संहितपुष्पजालां मृगीदृशो वासवरत्नरेखां सचित्रपुङ्खामिव मन्मथज्या करैरुदग्रैः स्फुरतां मणीनां मञ्जुस्वना माधवपादुके त्वम् अनूपदेशे कनकापगायाः कलेः प्रवेशं प्रतिषेधसीव आक्रान्तवेदिर्भवती तदानीम् अदर्शि मुक्तान्वितशोणरत्ना करग्रहार्थं भरतेन भूम्याः लाजोत्करैर्वह्निशिखेव कीर्णा पत्रलामणिगणैर्हिरण्मयी भासि रङ्गपतिरत्नपादुके केळिमण्टपगता गतोचिता भूमिकेव गरुडेन कल्पिता उन्नतं बलिविरोधिनस्तदा पादुके पदसरोजमाश्रिता मौक्तिकस्तबकमद्य संहितं व्योमषट्पदतुलामलम्भयः कोमलाङ्गुलिनिवेशयन्त्रिका न्यस्तमौक्तिकमयूखदन्तुरा मङ्गलानि वमसीव देहिना रङ्गराजमणिपादुके स्वयं पङ्कजासहचरस्य रङ्गिणः पादुके निजपदादनन्तरं न्यस्यतस्त्वयि जगन्ति जायते नागभोगशयनं निरङ्कुशम् साधयन्ति मधुवैरिपादुके साधवस्थिरमुपायमन्तिमं त्वत्प्रवृत्तिविनिवर्तनोचित स्वप्रवृत्तिविनिवर्तनान्वितं नन्दसूनुपदपद्ममिन्दिरा पाणिपल्लवनिबीडनासहं पादुके तव बलेन पर्यभूत् ऊष्मळामुरगमौलिशर्करा मणिनिकरसमुत्तैः सर्ववर्णामयूखैः प्रकटितशुभनादा पादुके रङ्गभर्तुः निखिलनिगमसूतेर्ब्रह्मणस्तत्सनाथा अवगमयसि हृद्यामर्धमात्रां चतुर्थीं श्रुतिविषयगुणात्वं पादुके दैत्यहन्तुः सततगतिमनोज्ञा स्वेन धाम्ना ज्वलन्ती जनितभुवनवृद्धिः दृश्यसे स्थैर्ययुक्ता विधृतनिखिलभूता वैजयन्ती वमाला रघुपतिपदसङ्गाद् राज्यखेदं त्यजन्ती पुनरपि भवती स्वान् दर्शयन्ती विहारान् अभिसमधितवृद्धिं हर्षकोलाहलानां जनपदजनितानां ज्यायसा सिञ्जितेन हरिचरणमुपग्नं पादुके संश्रितायाम् अधिगतबहुशाखं वैभवं दर्शयन्त्या अभजत विधिहस्तन्यस्तधर्मद्रवाया त्वयि मुकुलसमृद्धिं मौक्तिकश्रीस्तदानीं कनकरुचिरकान्तिः कल्पिताशोकभारा कृतपदकमलश्रीः क्रीडता माधवेन दिशि दिशि सुमनोभिर्दर्शनीयानुभावा सुरभिसमयलक्ष्मीं पादुके पुष्यसि त्वं प्रणिहितपदपद्मा पादुके रङ्गभर्तुः शुभतरगतिहेतुश्चारुमुक्ता प्रवाळा स्थिरपरिणतरागां शुद्धबोधानुबद्धां स्वजनयसि मुनीनां त्वन्मयीं चित्तवृत्तिं विरचितनवभागा रत्नभेदैर्विचित्रैः
विविधविततरेखा व्यक्तसीमा विभागा हरिचरणसरोजं प्रेप्सतामर्चनीयं प्रथयसि नवनाभं मण्डलं पादुके त्वं परिणतगुणजाला पङ्क्तिभिर्मौक्तिकानां बहुविधमणिरश्मिग्रन्थिबन्धाभिरामा रघुपतिपदरक्षे राजवाह्यस्य कुम्भे कलितरुचिरभूस्त्वं कापि नक्षत्रमाला चरितनिखिलवृत्तिश्चारुपद्मासनस्था गुणनिबिडितमुक्ता पङ्क्तिबद्धाक्षमाला सविधमदिवसन्ती पादुके रङ्गभर्तुः चरणकमलमन्तर्बिम्बितं ध्यायसीव अनुपदि परिरक्षन्नेकपुत्राभिमानात् भुवनमिदमशेषं पादुके रङ्गनाथः निजपदनिहितायां देवि तिष्ठन् व्रजन्वा त्वयि निहितभरोऽभूत् किं पुनः स्वापमृच्छन् त्वरितमुपगतानां श्रीमतो रङ्गभर्तुः त्वदुपहितपदस्य स्वैरयात्रोत्सवेषु मुखरयति दिगन्तान् मुह्यतां त्वत्प्रशस्तौ विहितकुसुमवृष्टिर्व्यावघोषी सुराणां मनसि नियमयुक्ते वर्तमाना मुनीनां प्रतिपदमुपयान्ति भावनीयक्रमत्वं श्रुतिरिव निजशब्दैः पादुके रङ्गभर्तुः पदमनितरगम्यं व्यङ्क्तुमर्हा त्वमेव अविकलनिजचन्द्रा लोकसन्दर्शनीया प्रतिकलमुपभोग्या पादुके रङ्गभर्तुः मुकुलयितुमशेषं मौक्तिकज्योत्स्नयानः प्रभवसि तिमिरौघं पौर्णमासी निषेव हंसश्रेणी परिचितगतिर्हारिणी कल्मषाणां मौळौ शम्भोस्तितिमधिगता मुग्धचन्द्रानुबद्धा राज्ञामेका रघुकुलभुवां सम्यगुत्तारिका त्वं काले तस्मिन् क्षितिमधिगता पादुके जाह्नवीव स्वच्छाकारां श्रुतिस्वरभितां स्वादुभावोपपन्नां मार्गे मार्गे महितविभवां पादुके तीर्थभेदैः शीतस्पर्शां श्रमविनयिनीं गाहते मन्दमन्दं क्रीडालोलः कमलनिलया दत्तहस्तो युवा त्वमाम् अभ्यस्यन्त्योः क्रममनुपमं रङ्गभर्तुर्विहारे स्थाने स्थाने स्वरपरिणतिं लम्बितस्तत्तदर्हां पर्यायेण प्रहितपदयोः पादुके श्रुत्युदारः शिञ्जानादस्फुरति युवयोः शृङ्खलाबन्धरम्यः आसन्नानां दिवसमपुनर्नक्तमापादयन्ती स्फीतालोकामणिभिरभितः प्राणिनामस्तदोषा प्रह्वैर्जुष्टा विबुधनिवहैः पादुके रङ्गभर्तुः पादाम्बोजे दिशति भवति पूर्वसन्ध्येव कान्तिं रम्यालोकाललितगमना पद्मरागाधरोष्टी मध्ये क्षामा मणिवलयिनी मौक्तिकव्यक्तहासा श्यामा नित्यं हरितमणिभिः शार्ङ्गिणः पादरक्षे मन्ये धातुर्भवसि महिला निर्मितौ मातृका त्वं स्थित्वा पूर्वं क्वचन भवति भद्रपीठस्य मध्ये रत्नोदञ्चत्किरणनिकरा रङ्गिणः पादरक्षे या कीर्णानां नृपतिविरहाद् देवि वर्णाश्रमाणां नूनं सीमा विभजनसहं निर्ममे सूत्रपातम् मातुर्मञ्जुस्वनपरिणतप्रार्थनावाक्यपूर्वं निक्षिप्तायां त्वयि चरणयोः पादुके रङ्गभर्तुः त्वय्यायत्तं किमपि कुशलं जानतीनां प्रजानां पर्याप्तं तन्न खलु न भवत्यात्मनिक्षेपकृत्यम् नित्यं रङ्गक्षितिपतिपदन्यासधन्यात्मनस्ते शिञ्जानादं श्रवणमधुरं पादुके दीर्घयन्तः काले तस्मिन्
विगमक्लेशजातं विहन्युः सन्तापं नस्तरुणतुलसी गन्धिनो गन्धवाहाः संसाराद्वश्रमपरिणतं संश्रितानां जनानां तापं सद्यः शमयितुमलं शार्ङ्गिणः पादुके त्वं चन्द्रापीडे प्रणमति नवां चन्द्रिकामापि बद्भिः धारानिर्यत्सलिलकणिका शीकरैश्चन्द्रकान्तैः वज्रोपेतां वलबिदुपलश्यामलां मञ्जुघोषां मुक्तासारां मधुरचपलां वीक्ष्य विष्णोः पदयत्वा हर्षोत्कर्षादुपरि चलयन् पादुके चन्द्रकान्तं धत्ते नित्यं धृतघनरुचिस्ताण्डवं नीलकण्ठः श्रीरङ्गेन्दोश्चरणकमलं तादृशं धारयन्ती काले काले सह कमलया क्लिप्तयात्रोत्सवश्रीः गत्वा गत्वा स्वयमनुगृहद्वारमुन्निद्रनादा पौरान्नित्यं किमपि कुशलं पादुके पृच्छसीव चतुरविहारिणीं रुचिरपक्षरुचिं भवतीं मनसि जसायकासनगुणोचितमञ्जुरवाम् अनुपदमाद्रिये महेन्द्रशिलामहितां हरिचरणारविन्दमकरन्दमधुव्रतिकां कनकरुचाजटामुरगमौलिमणीन्मणिभिः त्रिदिव्यतरङ्गिणीं तरलमौक्तिकदीधितिभिः कुटिलतया क्वचित् शशिकलामधरीकुरुषे मुररिपुपादुके पुरभिदः शिरसा विधृता काले तल्पभुजङ्गमस्य भजतः काष्ठां गतां शेषतां मूर्तिं कामपि वेद्मि रङ्गनृपतेश्चित्रां पदत्रद्वयीं सेवानम्रसुरासुरेन्द्रमकुटी शेषापटी सङ्गमे मुक्ता चन्द्रिकयेव या प्रथयते निर्मोकयोगं पुनः चन्द्रापीडशिखण्डचन्द्रशिखरच्योतत्सुधा निर्जर स्तोकाश्लिष्टसुरेन्द्रशेखररजस्त्यानां स्तुमः पादुकां ब्रह्मस्तम्भविभक्तसीमविविधक्षेत्रज्ञसर्गस्थिति ध्वंसानुग्रहनिग्रहप्रणयिनी या सा क्रियारङ्गिणः लक्ष्मीनूपुरसिञ्जितेन गुणितं नादं तवाकर्णयन् अन्नाज्जिघ्रन्निगमान्तगन्धतुलसीदामोत्थितं सौरभं काले कुत्रचिदागतं करुणया सार्धं त्वया चाग्रतः पश्येयं मणिपादुके परतरं पद्मे क्षणं दैवतम् वहति क्षितिव्यवहितां सोऽपि त्वां गतिषु पादुके रङ्गी कमटपतिभुजगपरिबृढ करिवरकुलशिखरि भूमिकाभेदैः वहति क्षितिव्यवहितां सोऽपि त्वां गतिषु पादुके रङ्गी कमटपतिभुजगपरिबृढ करिवरकुलशिखरि भूमिकाभेदैः इति श्रीपादुकासहस्रे प्रकीर्णपद्धतिः 39